ଆଜ୍ଞା, ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। समेधाग्निन्दो वस्यता घृतैर्वोधायता तेथेम् आस्मिन्नाहवियाजुहोतना सुसामिद्धाय शोचिषे घृतं ते ब्रह्मोहोतना अग्नये जातवेदसे तं त्वा समिद्भिरङ्गिरो घृतेन वर्धयामसे बृहच्चोचाय विष्ठिया ओपत्वाग्ने हविष्माते घृताचेर्यन्तु हर्यता ससुवा समेधो मम भोर्भुवस्वरदौरीव भुवोम्ना भूमिरेव परिमणा तस्यास्ते पृथिवी देवयजने पृष्ठे अग्निमन् नादमन्नादायादाधे आयङ्गो प्रशने रक्रामे दसानन मातरं पुरः पितरं च प्रयंश्चाः अन्तश्चारते रोचनास्य प्राणादपानते व्यख्यन्माहिसो दिवं मा ॐ हरिः।